शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अगजाननपद्मार्कं गजाननमहर्निशम् अनेकदन्तं भक्तानाम् एकदन्तमुपास्महे गुरवे सर्वलोकानां विषजे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादशङ्करं लोकशङ्करम्। ॐ श्री सरस्वत्यै नमः। ॐ श्रीमात्रे नमः। भूमौ स्खलितपादानां भूमिरेवावलम्बनं त्वयि जातापराधानां त्वमेव शरणं शिवे। शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलः स्पन्दितुमपि। अतस्त्वामाराध्यां हरिहरविरिञ्चादिभिरपि प्रणन्तुं स्तोतुं वा कथमकृतपुण्यः प्रभवति। तनीयां सम्पांसुं तव चरणपङ्केरुहभवं विरिञ्चि सञ्चिन्वन् विरचयति लोकानविकलं। वहत्येनं सौरिः कथमपि सहस्रेण शिरसां हरसंक्षुद्यैनं भजति वसितो धूलनविधिम्। अविद्यानामन्तस्तिमिरमिहिरद्वीपनगरी जडानां चैतन्यस्तबकमकरन्दश्रुतिझरी दरिद्राणां चिन्तामणि गुणनिका जन्मजरदौ निमग्नानां दंष्ट्रा मुररिपुवराहस्य भवति। त्वदन्यः पाणिभ्यामभयवरदो दैवतगणः त्वमेका नैवासि प्रकटितवराभीत्यभिनया। भयात्रातुं दातुं फलमपि च वाञ्छासमधिकं शरण्ये लोकानां तव हि चरणावेव निपुणौ। हरिस्त्वामाराध्या प्रणतजनसौभाग्यजननीं पुराणाली भूत्वा पुररिपुमपि क्षोभमनयत्। स्मरोऽपि त्वां नत्वा रतिनयनलेखेन वपुषा मुनीनामप्यन्तः प्रभवति मोहाय महताम्। धनुः पौष्पं मौर्वी मधुकरमयी पञ्चविशिखाः वसन्तः सामन्तो मलयमरुदायो धनरदः। तदाप्येकः सर्वं हिमगिरिसुते कामपि कृपाम् अपाङ्गाते लब्ध्वा जगति गमनङ्गो विजयते। वणत्काञ्चीदामा करिखलभकुम्भस्तनता परीक्षीणामध्ये परिणतशरच्चन्द्रवदना। धनुर्बाणापासं शृणिमपि ददाना करतलैः पुरस्तादास्तां नः पुरमदितुराहो पुरुषिका। सुधा सिन्धोर्मध्ये सुरविडपि वाटी परिवृते
चिन्तामणि गृहे शिवाकारे मञ्चे परमशिवा पर्यङ्कनिलयां शिवाकारे मञ्चे परमशिवा पर्यङ्कनिलयां भजन्ति त्वां धन्याः कतिचन चिदानन्दलहरी महीमूलाधारे कमपि मणिपुरे हुतवहं स्थितं स्वाधिष्ठाने हृदि मरुतमाकाशमुपरि मनोऽपि भ्रूमध्ये सकलमपि भित्त्वा कुलपदं सहस्रारे पद्मे सहरहसि पत्या विहरसे सुधाधारसारैः चरणयुगलां तर्विगलितैः प्रपञ्चं सिञ्चन्ति पुनरपि न